ॐ श्री गणेशाय नमः। अथ देवी क्षमा प्रार्थना। अपराधसहस्राणि क्रियन्ते हर्निशं मया, दासोऽयमिति मां क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं, पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी, यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरेत्, यां गतिशमवाप्नोति न तां ब्रह्मादयः शूरा। शापराधोऽस्मि शरणं प्राप्तस्त्वां जगदम्बिके, इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानादिविस्मृतेर्भ्रान्त्या यत्न्यूनम् अधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे, गृहाणाचार्मिमां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुह्यगोप्त्री त्वं गृहाणास्मत्कृतं जपं, सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। श्रीदुर्गार्पणमस्तु। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके, शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते।